भूतनाथश्च भूतात्मा भूतभावनः क्षत्रज्ञः क्षेत्रपालश्च क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्धिदः सिद्धिसेवितः कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमय सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वहि य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन्न च भूतभयं तथा सर्वं प्रशम्याति भयं भैरवकीर्तनात्